प्रथमं षण्मुखं च द्वितीयं गजाननानुजं तृतीयं वल्लीवल्लभं च चतुर्थं क्रौञ्चभेदकं पंचमं देवसेनानीं च षष्ठं तारकभञ्जनं सप्तमं द्वैमातुरं च अष्टमं ज्ञानबोधकं नवमं भक्तवरदं च दशमं मोक्षदायकं एकादशं शक्तिहस्तं च द्वादशम् अग्नितेजसम्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्री आञ्जनेयं प्रसन्नाञ्जनेयं प्रभादिव्यकायं प्रकीर्तिप्रदायं भजे बालगात्रं भजेऽहं पवित्रं भजे रुद्ररूपं भटञ्चन्।